तो मैं अभी महान विराट जागता विराजोऽधिपूरुषः जातोऽत्यर्चिता तस्याद्भवमिमतोऽपुरः यत्पुरुषेण हविषा देवायज्ञमदन्मता तदन्तोऽस्यादीताज्यं ग्रीष्मगिद्मश्रद्दभिः सप्तास्यासन् परिदयः सप्तसमितकृताः देवायज्ञं तन्वानाः अबद्धं पुरुषं वसुं तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमकृतः तेन देवाकजन्ता आध्यार्षकस्तके तस्माद्यज्ञा सर्वतः रजस्सामानजज्ञरे छन्दाकं तज्ञरेह तस्मात् यजस्तस्मा अजागता तस्मादस्मा अजागन्ता एके च भयातदः गावोः जज्ञरे तस्मात् तस्माज्जाता अजापयः यत्पुरुषं यदतुः अतिदाव्यकल्पयन् मुखं यकस्य को बाहो आवोरुवाता उच्येते ब्राह्मणो अस्मकमासीत् बाहुराजन्यकृतः पुरोचतस्तिगद्वैश्यः भ्यागं सोद्रो अजागता इन्द्रमामनसो जातः यक्षोस्तोर्य अजागता मुखादिन्द्रश्चाग्निश्च प्राणाद्वागरजागता आभ्या आदिरन्तरिक्षं हेत्नौद्यौ समवर्तता अभ्यां भूमिति सत्तोत्रात् तथा लोकाकम् अकल्पयन् वेदाः वेदं पुरुषं महान्तम् आदित्यवर्णं तमदत्तपारे सर्वाणि रूपाणि चित्तधीरः नामानि कृत्वा विवदन् यथास्ते धाता पुरस्तार्जमताजहार चक्रप्रविद्वान् मृधिरश्रधत्रः मेवं विद्वान्नमृतेह भवति आण्यः पन्ता अयनाय विद्यते यज्ञेन यज्ञमघिजन्तुदेवाः तानि धर्माणि प्रथमाण्यासन् देहनाकं महिमानस्य चिन्ते यत्र पूर्वे ताभ्यास्सन्ति देवाः अभ्यसम्भोधपृथिवेरथा अच्छ विश्वकन्मणसमवर्तदादि तस्य तुष्टावदिद्रोपमेति तत्पुरुषस्य विश्वमाजालमग्रे वेदाः वेदं पुरुषं महान्तम् आदित्यवर्णं तमतः परस्तात् अमेवं विद्वान्नमृतेह भवति आण्यः पन्ता विद्यदेयनाय प्रजापतिश्चरजगद्भे विद्यते यनाय प्रजापतिश्चरजगद्भे अन्धः अजायमानो बहुधा विजागते तस्य धीरा प्रजानं योनिं मरीचीनामनमिच्छन्ति वेददः यो देवेभ्यातपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मण्यनगन्धः देवा अग्रेतब्रुवन् यस्येवं ब्राह्मणो विद्यात् अस्य देवासंवदे ऐश्यते लक्ष्मीस्तपत्न्यो अहोरात्रे वात्रे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनुषाणाम् अवं मनुषाणां सर्वं मनुषाणाम् ॐ दच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदके दैवी स्वस्तिरस्तुनः स्वस्तिन्मानुषेभ्यः ऊर्ध्वं च गातभेषजम् अन्न अस्तु त्रिपदे शञ्जतुष्पदे ॐ शां तिष्ठां तिष्ठां तिः।